श्रीगुरुभ्यो नमः हरिः ॐ अग्निमीले पुरोहितं यज्ञस्य देवमृत्विजम् होतारं रत्नधातमम् अग्निः पूर्वे स देवाङ्केह वक्षते अग्निना रयिमश्नवत्कोशमेव दिवे दिवे यशसं वीरवत्तमम् अग्नेयै यज्ञमध्वरं विश्वतः परिभोरसि स यद्देवेषु गच्छति अग्निर्होता कविक्रतुः सत्यश्चित्रस्रवस्तमः देवो देवेभिरागमत यदङ्गदासुषे त्वमग्नेः भद्रं करिष्यसि तवेत्तत्सत्यमङ्गिरः उपत्वाग्ने दिवे दिवे दोषावस्तद्धिया वयम् नमो भरन्त एमसि राजन्तमध्वराणां गोपामृतस्य दिदिविम् वर्धमानं स्वेदमे सनः पितेवसो न वेग्नेशोपायनो भव स च स्वानस्वस्तये वायवायाहि दर्शत हरिः ओ